उपञ्चधासो देशे भवश्चरिता पञ्चप्राणं समर्पयामि क्षेत्रपालमण्डलदेवताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि शुद्धात्मनीयं जलं समर्पयामि। मणिमानसयाश्विनाः सेतः सेताक्षोरुणसे रुद्राय पशुपतये श्यामावलिता रौद्रानभोरूपाः पर्जन्याः शुद्धोदकस्नानं समर्पयामि क्षेत्रपालमण्डलदेवताभ्यो नमः। वस्त्रोपवस्त्रम् वस्त्रोपवस्त्रं समर्पयामि क्षेत्रपालाय नमो नमः। यज्ञोपवीतम् ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्याजं पुरास्ता आयुष्यमग्रां रविमञ्चशुभ्रां यज्ञोपवीतं वयमस्तु तेजः। यज्ञोपवीतं समर्पयामि क्षेत्रपालमण्डलदेवताभ्यो नमः। गन्धः नर्वाकन स्वामिं स्वां बृहत्पतिः त्वामोघदे सोमो राजा विद्वान् यक्षमादमुच्यत। गन्धं समर्पयामि स्नानं समर्पयामि पुष्पाणि पुष्पमालाम् ॐ मोखधीः प्रतिमोदध्वां पुष्पवतीः कशोवरीः अश्वा इव सहित्वरीर्भिरुदः पुष्पाणि पुष्पमालानि च समर्पयामि क्षेत्रपालमण्डलदेवताभ्यो नमः। पुष्पाणि समर्पयामि नानापरिमलद्रव्याणि ॐ अहिरिव भोगैः पर्येति बाहुं ध्याय हेतिं परिबाधमानः सगनो विश्वा वायुना उमागन्धं परिपातु विश्वतः। नानापरिमलद्रव्याणि समर्पयामि क्षेत्रपालमण्डलदेवताभ्यो नमः।